मलये चैव ये सर्वाः कर्कोटक प्रमुखाश्च ये नमोऽस्तुते सुप्रेता प्रसन्ना सन्तु मे सदा धर्मलोके च ये सर्वाः वैतरण्या समाश्रिताः नमोऽस्तुते सुप्रेता प्रसन्ना सन्तु मे सदा ये सर्वा पर्वते येषु तरे सन्ध्यतु संसिताः नमोऽस्तुते सुप्रेता प्रसन्ना सन्तु मे सदा ग्रामे वा यदि वा रण्ये ये सर्वा प्रचरन्ति हि नमोऽस्तुते सुप्रेता प्रसन्ना सन्तु मे सदा पृथिव्यां चैव ये सर्पाः विरसंसिताः नमोऽस्तुते सुप्रेता प्रसन्ना सन्तु मे सदा रसातले च ये सर्पाः अनन्ताद्या महाबलाः नमोऽस्तुते सुप्रेता प्रसन्ना सन्तु मे सदा नर्मदायै नमः प्रातर्नर्मदायै नमो ऋषे नमोऽस्तु नर्मदे तुभ्यं त्राहि मा विशसत्पदः पडामणि सहस्राणं चायोज्जलमहोज्जलं सर्वनागपतिं शेषं